श्री दुर्गा सप्तशती। ॐ मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्र जपे विनियोगः। ध्यानम्। ॐ अक्षस्रक्परशुं सुकुलिसं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं चचर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युग्धं पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ततः पराजिता देवः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजो यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांश स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारि विचेष्टितं शरणं वः प्रसन्नाः स्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रेणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैत्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभुन्नारि व्याप्तलोकत्रयं त्विषा यदभुच्छाम्भवं तेजस्तेनाजायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादो तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्तः सम्भूतः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दितः शूलं शूलाद्विनिष्कृत्य ददौ तस्यै पिनाकधृके चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः
शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधि वज्रमिन्द्रः समुत्पाद्य कुलेशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामयिरावतात् गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बोपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुं समस्तरोमकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलो तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्यूरसि चापरान् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायताति महता प्रतिशब्दो महानभूत् चक्षुभुः सकलालोकः समुद्राश्च च कम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधरः जयेति देवाश्च मुदा तामुचुः सिंहवाहिनीं तुष्टुबुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुदायुधः आहा किमेतदिति क्रोधा दाभास्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्या नतभुवं किरीटोल्लेखिताम्बरां क्षोभिताशेषपातालां धनुर्जानिः स्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानि चिक्षुराक्षो महासुरः यूधे चामरश्चान्यै चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः रुदग्राक्षो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः 50 नियुतैरशिलोमा महासुरः अयुतानां शतैः षड्भिर्बाष्कलो युधे रणे गजबाजिसहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाक्षो युतानां च 50 युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहैर्वृतः युधुः संयुगे देव्या सह तत्र महासुरः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभुन्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुशलैस्तथा
युधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशंस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतशटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुतासनः निःश्वासान्मुमुते यांश्च युध्यमाना रणेऽम्बिका त एव सद्यः सम्भूता गणः शतसहस्रशः युधुस्ते परशुभिर्भिन्दिपालाशिपट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहितः अवादयन्त पटहान् गणः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा जान्यानकर्षयत् केचित् द्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शयेरते पेमुश्च केचिद्रुधिरं मुसलेन भृशं हतः केचिन्निपतिता भूमौ भिन्नः शूलेन वक्षसि निरन्तरः सरोघेण कृतः केचिद्रणाजिरे स्येनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनः केषाञ्चिद्बाहवश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारितः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुरः एकबाह्वखिचरणः केचिद्देव्या द्विधा कृतः छिन्नेऽपि चान्ये शिरसि पतितः पुनरुत्थितः कबन्धा युधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्त्युष्टिपाणयः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्स महारणः शोणितोघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा वह्नि तृणदारु महाचयम् स च सिंहो महानाद मुस्सृजन्धूतकेसरः शरीरेभ्यो मरारेणा मसूनीव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुसुर्देवाः पुष्पवृष्टिमुचो दिवि। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयः।